हरिद्रंजपजानी तंदेवी कल्याणदायिनी सौभाग्यवर्धनं दिव्यं ददामि हरवल्लभे इति हरिद्रोदकस्नानं समर्पयामि गन्धद्वारान्तरागरितां ईश्वरीगुं सर्वभूतानां ताम्यो भक्वजे श्रियम् अप्सरस्सुयो गन्धो गन्धर्वेषु जगत्यशः दैवोजो मानुषो गन्धः समागन्धः सुरभिर्दुषदा शोभां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति हिरण्यरूपस्य हिरण्यसङ्ग्रहः पान्नपात्से हिरण्यवर्णः हिरण्यजात्पर्योने निषद्याः नमस्मै नमो व्रातपतये नमो गणपतये नामप्रथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शुभसुदाय श्रीवरदमूर्तये नमो नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिः